ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। मन की बात कार्यक्रमे पुनः एकवारं सम्पर्कावसरः आगतः। अद्यतनः एषः अङ्कः मां भावुकं करोति। मम पूर्वकालिकानि संस्मरणानि मां बोधयन्ति। अत्र कारणमस्ति यत् मन की बात कार्यक्रमे अस्माकं यात्रायाः 10 वर्षाणि पूर्णानि जायमानानि सन्ति। 10 वर्षाणां पूर्वं मन की बात प्रसारणस्य प्रारम्भः अक्टोबर मासे 3 दिनाङ्के विजयादशम्यां जातमासीत्। अथ च कियान् पवित्रः संयोगः एषः यत् ऐषमः अक्टोबर मासे 3 दिनाङ्के यदा मन की बात कार्यक्रमस्य 10 वर्षपूर्तिः भविष्यति तदा नवरात्रपर्वणः प्रथमदिनं भविष्यति। मन की बात कार्यक्रमस्य सुदीर्घयात्रायाम् एतादृशानि बहूनि संस्मरणानि सन्ति यानि अहं कदापि विस्मर्तुं नैव शक्नोमि। अस्माकं मन की बात कार्यक्रमस्य कोटिशः श्रोतारः एतस्यां यात्रायां मम तथाभूताः सहयोगिनः आसन्, येषां सहयोगं निरन्तरम् अहम् अवाप्तवान्। देशस्य विविधकोणेभ्यः ते सूचनाः प्रेषितवन्तः। मन की बात कार्यक्रमस्य श्रोतारः एव वस्तुतः अस्य कार्यक्रमस्य मुख्य सूत्ररूपाः सन्ति। सामान्यतया काचित् अवधारणा लोकेषु भवति यावत् चटपटी बाते इति प्रजल्पनं नैव भवेत्, वृथा कथासंलापः न भवेत् तावत् चर्चा विषयः प्रमुखतां नैव आवहति। परं मन की बात कार्यक्रमेण इदं प्रमाणितं यत् देशवासिनः रचनात्मिकाः सूचनाः आलक्ष्य अतितरां रुचिमन्तः वर्तन्ते। रचनात्मिकाः वार्ताः, प्रेरणाप्रसङ्गाः, उत्साहप्रदाः गाथाः च जनेभ्यः रोचन्ते। यथा चकोर नामधेयः एकः पक्षी भवति यस्य विषये ख्यातमस्ति यत् असौ केवलं वृष्टिजलम् एव पिबति। मन की बात कार्यक्रमे वयं दृष्टवन्तः यत् जनाः अपि चकोरवत् देशस्य उपलब्धीः, लोकानां सामूहिकोपलब्धीः च अत्यन्तं गर्वेण श्रद्धया च शृण्वन्ति। मन की बात कार्यक्रमस्य 10 वर्षाणां यात्रया एतादृशी एका माला सज्जिता अस्ति यत्र प्रत्येकस्मिन् अङ्के अस्माभिः सह नूतनाः गाथाः, नूतनानि कीर्तिमानानि, नूतनव्यक्तित्वानि च संयुक्तानि सन्ति। अस्माकं समाजे सामूहिकभावनया सह यान्यपि कार्याणि भवन्ति तानि कार्याणि मन की बात कार्यक्रमद्वारा सम्माननं प्राप्नुवन्ति। मम मनः तु तदा प्रभृति एव गर्वान्वितं भवति यदा अहं मन की बात इत्येतदर्थम् आगतानि पत्राणि पठामि। अस्माकं देशे अतितरां प्रतिभावन्तः जनाः सन्ति, तेषु च देशस्य समाजस्य च सेवायाः भावः अस्ति। ते निस्वार्थभावेन लोकसेवायै स्वीयं पूर्णं जीवनं समर्पयन्ति। तेषां विषये ज्ञात्वा अहम् ऊर्जान्वितः भवामि। मन की बात कार्यक्रमस्य एषा समग्रा प्रक्रिया मत्कृते मन्दिरे भगवद्दर्शनम् इव अस्ति। मन की बात इत्यत्र आगतं प्रत्येकं विषयं, प्रत्येकघटनां, प्रत्येकपत्रं च यदा अहं स्मरामि तदा इत्थं भासते यत् भगवत्स्वरूपस्य जनता जनार्दनस्य दर्शनं करोमि इति। सखायः अहम् अद्य दूरदर्शनेन, प्रसारभारत्या, आकाशवाण्या च सह सम्बद्धानां सर्वजनानाम् अपि प्रशंसनं करोमि। तेषां सततप्रयासैः मन की बात कार्यक्रमस्य महत्वपूर्णं प्रयाणकं यावत् सम्प्राप्तः। अहं विभिन्नाः टीवी चैनल्स् इति दृश्यवाहिनीः, क्षेत्रीय दृश्यवाहिनीः च प्रत्यपि आभारं प्रकटयामि याः यथावसरम् एनं कार्यक्रमं प्रसारितवत्यः। मन की बात कार्यक्रमद्वारा वयं यान् विषयान् उपस्थापितवन्तश्च तान् आधृत्य अनेके जनसञ्चारसमवायाः अपि विविधप्रयासान् कृतवन्तः। अहं मुद्रणजनसञ्चारमाध्यमेभ्यः अपि धन्यवादं ददामि यतः ते अत्रोक्तान् विषयान् गृहं गृहं प्रति प्रापितवन्तः। अहं तेभ्यः यूट्यूबर्स् इत्येतेभ्यः अपि धन्यवादं ददामि ये मन की बात विषये अनेकान् कार्यक्रमान् निर्मीय स्थापितवन्तः। देशस्य 22 भाषाभिः सह 12 वैदेशिकभाषासु अपि एषः कार्यक्रमः लोकैः श्रूयते।
अहं प्रसीदामि यदा जनाः कथयन्ति यत् ते मन की बात कार्यक्रमं स्वीय स्थानीय भाषायां श्रुतवन्तः। भवत्सु प्रायः बहवः जानन्ति यत् मन की बात कार्यक्रमे आधारिता एका प्रश्नमञ्च स्पर्धा अपि प्रवर्तमाना अस्ति, यस्यां काचित् अभिव्यक्तिः सहभागितां कर्तुं शक्नोति। mygov.in इत्यन्तर्जालपुटम् उद्घाट्य भवन्तः एतस्यां स्पर्धायां सहभागं कर्तुं शक्नुवन्ति, पुरस्कारान् चापि जेतुम् अर्हन्ति। अधुना एतस्मिन् महत्वपूर्णे प्रयाणके अहं पुनः एकवारं भवतां सर्वेषाम् आशीर्वादं कामये यत् पवित्रमनसा पूर्णसमर्पणभावेन चाहम् एवं प्रकारेण एव भारतवासिनां महानतायाः गीतानि सततं गायेयम्। देशस्य सामूहिक शक्तिम् एवं प्रकारेण वयं मिलित्वा उत्सवरूपेण आचरेम। ईश्वर समक्षम् एषा एव मदीया प्रार्थना, जनता जनार्दनस्य च समक्षं निवेदनमस्ति। मम प्रियाः देशवासिनः, विगतेभ्यः कतिपयेभ्यः सप्ताहेभ्यः देशस्य विभिन्नेषु भागेषु अत्यधिका वृष्टिः प्रवर्तमाना अस्ति। वृष्टेः एतत् वातावरणम् अस्मान् स्मारयति यत् जलसंरक्षणं कियद् आवश्यकम्। वृष्टिदिनेषु संरक्षितं जलं जलाभावपरेषु संकटमासेषु अत्यन्तं सहायतां करोति। अतश्च एषा एव कैच द रेन प्रभृत्यभियानानां भावना अस्ति। मम प्रसन्नता अस्ति यत् जलसंरक्षणमालक्ष्य अनेके जनाः नूतनान् पदक्षेपान् कुर्वन्ति। एतादृशः एव कश्चन प्रयासः उत्तरप्रदेशस्य झांसी जनपदे दृष्टिं गतः। भवन्तः जानन्ति एव यत् झांसी जनपदः बुन्देलखण्डे अस्ति। तस्य च अभिज्ञानं जलाभावसमस्यान्वितेन क्षेत्ररूपेण अस्ति। अत्र झांसी जनपदे कतिपय महिलाः घुरारी नद्याः नूतनं जीवनं कल्पितवत्यः। एताः महिलाः स्वयंसेवी समूहैः सम्बद्धाः सन्ति। अथ एताः जलसहेली अर्थात जलमित्र रूपेण एतस्य अभियानस्य नेतृत्वं कृतवत्यः। एताभिः महिलाभिः प्रायः मृतभूता घुरारी नाम्नी नदी इत्थं रूपेण संरक्षिता यस्य केनापि कल्पनापि न कृता आसीत्। एतानि जलमित्राणि रज्जुस्यूतेषु सिकतां प्रपूर्य चेक डैम इति बन्धं निर्मितवत्यः। तद्वारा वृष्टिजलस्य नाशः अवरुद्धः, अथ च नदी जलपूरिता जाता। एताः महिलाः सहस्राधिकानां जलाशयानां निर्माणे जीर्णोद्धारकार्ये चापि सोत्साहं सहभागितां कृतवत्यः, येन एतस्य क्षेत्रस्य वासिनां जलसमस्या तु अपगता, तेन सह लोकानां मुखेषु प्रसन्नताभावाः अपि समायाताः सन्ति। सखायः कुत्रचित् नारीशक्तिः जलशक्तिं संवर्धयति, कुत्रचिच्च जलशक्तिः अपि नारीशक्तिं सबलां करोति। मध्यप्रदेशस्य अतितरां प्रेरणादायी प्रयासयो विषये अहं ज्ञातवान्। अत्र डिण्डोरी इत्यस्य रयपुरा ग्रामे एकस्य विशाल तडागस्य निर्माणेन भूजलस्तरः अभिवृद्धः अस्ति। एतस्य लाभः ग्रामवासिनीभ्यः महिलाभ्यः अभवत्। अत्र शारदा जीविका स्वयं सहायता समूहेन सम्बद्धाः महिलाः मत्स्यपालनपरं नूतनं व्यवसायमपि प्राप्तवत्यः। एताः महिलाः फिश पार्लर इति मत्स्यापणमपि आरब्धवत्यः, यत्र मत्स्यानां विक्रयणेन तासाम् आयः अपि वर्धमानः अस्ति। मध्यप्रदेशे छतरपुरे अपि महिलानां प्रयासः अतितरां प्रशंसनीयः वर्तते। अत्र खोप इत्यस्मिन् ग्रामे अवस्थितः तडागः यदा शुष्कः जायमानः आसीत् तदा महिलाः तं तडागं पुनर्जीवितं कर्तुं संकल्पितवत्यः। हरिबगिया इति स्वयं सहायता समूहस्य एताभिः महिलाभिः प्रभूतमात्रायां तडागतः गाद इति आर्द्रमृत्तिका निष्कासिता। तडागतः च या आर्द्रमृत्तिका निष्कासिता तस्याः उपयोगेन एताः महिलाः अनुर्वरकभूम्यां फ्रूट फॉरेस्ट इति फलोद्यानं कृतवत्यः। एतासां महिलानां श्रमेण न केवलं तडागे अतिमात्रं जलम् आगतम्, अपि तु सस्यानाम् उत्पादने अपि वृद्धिः अभवत्। देशस्य विविधेषु कोणेषु प्रवर्तमानाः जलसंरक्षणस्य प्रयासाः एतत् संकटं समाधातुं सहायकाः सिद्धाः। मम पूर्णविश्वासः अस्ति यत् भवन्तः अपि आत्मनः परितः जायमानैः इत्थम्भूतैः प्रयासैः अवश्यं सम्पृक्ताः भविष्यन्ति। मम प्रियाः देशवासिनः, उत्तराखण्डे उत्तरकाश्यां
झाला इत्याख्यः सीमवर्ती ग्रामः अस्ति। अत्रत्याः युवानः स्वग्रामं स्वच्छं स्थापयितुं विशिष्टम् उपक्रमम् आरभन्त। ते स्वग्रामे धन्यवाद प्रकृते उत थैंक यू नेचर इत्यभियानं सञ्चालयन्ति। एतदन्तर्गतं ग्रामे प्रतिदिनं घण्टाद्वयं स्वच्छता क्रियते। ग्रामस्य वीथिषु क्षिप्तम् अवकरं संकलय्य तत्सर्वमपि ग्रामात् बहिः निर्धारिते स्थाने स्थाप्यते। एतेन झाला ग्रामः अपि स्वच्छः जायमानः अस्ति, अथ लोकाः अपि जागरूकाः भवन्ति। भवन्तः विचारयन्तु, एवं प्रकारेण यदि प्रत्येकं ग्रामः, वीथिः, वसति च स्वक्षेत्रे धन्यवादपरम् अभियानं समारभेत तर्हि महापरिवर्तनम् एव भवेत्। सखायः स्वच्छतामाधृत्य पुडुचेरी इत्यस्य समुद्रतटे अपि उत्तमम् अभियानं प्रवर्तमानमस्ति। अत्र रम्याजी नामधेया महिला माहे नगरनिगमस्य अथ समीपवर्ती क्षेत्रस्य यूनाम् एकस्य दलस्य नेतृत्वं कुर्वती अस्ति। एतस्य गणस्य सदस्याः स्वप्रयासैः माहे जनपदस्य क्षेत्रं विशिष्य समुद्रतटानि पूर्णतया स्वच्छानि कुर्वन्तः सन्ति। सखायः अहमत्र केवलं प्रयासद्वयस्य चर्चां कृतवान्, परं यदि वयं स्वपरितः अवलोकयेम तर्हि इदं जानीयाम यत् देशस्य प्रत्येकस्मिन् भागे स्वच्छताम् अवलम्ब्य बहवः विरला प्रयासाः जायन्ते। कतिपयदिनानाम् अनन्तरम् आगम्यमाने अक्टोबर मासे 2 दिनाङ्के स्वच्छ भारताभियानस्य 10 वर्षाणि पूर्णानि भविष्यन्ति। एषः अवसरः तेषां लोकानाम् अभिनन्दनस्य अस्ति ये एतत् अभियानं भारतीय इतिहासस्य विशालतम जनान्दोलनरूपेण परिवर्तितवन्तः। एषः महात्मा गान्धीवर्यं प्रति वास्तविक श्रद्धाञ्जलिः अस्ति, यः आजीवनम् एतस्मै उद्देश्याय समर्पितः आसीत्। सखायः अद्यत्वे एषा स्वच्छ भारताभियानस्य एव सफलता अस्ति यत् वेस्ट टू वेल्थ अर्थात् अपशिष्टेन समृद्धिः इत्ययं मन्त्रः लोकप्रियः जायमानः अस्ति। जनाः रेड्यूस, रीयूज, रिसाइकल इत्येतेषाम् अर्थात् न्यूनीकरणस्य, पुनर्प्रयोगस्य, पुनर्निर्मितेश्च विषये वार्तां कुर्वन्तः सन्ति। तदर्थम् उदाहरणानि कथयन्ति। यथा नाम केरलराज्ये कोझिकोड इत्यत्र एकस्य अद्भुतप्रयासस्य विषये अहं ज्ञातवान्। अत्र 74 वर्षीयः सुब्रह्मण्यं वर्यः 23,000 आसन्दान् परिष्कृत्य पुनः प्रयोगार्हान् कृतवान्। जनाः तु तं रेड्यूस, रीयूज, रिसाइकल इति RRR अर्थात् न्यूनीकरणस्य, पुनर्प्रयोगस्य, पुनर्निर्मितेश्च पुरोधा इत्यपि कथयन्ति। तस्य एते विरलप्रयासाः कोझिकोड इत्यस्य सिविल स्टेशन इत्यत्र लोकनिर्माण कार्यालये अथ LIC इत्येतेषु कार्यालयेषु द्रष्टुं शक्याः। सखायः स्वच्छताम् अवलम्ब्य प्रवर्तमानम् अभियानम् अस्मान् अधिकाधिकैः जनैः सह योजयति। एतादृशं चाभियानम् एकदिनात्मकम् उत एकवर्षात्मकं न भवति, अपितु युगानि यावत् निरन्तरं प्रवर्तते। एतादृशः स्वच्छतापरः अस्माकं स्वभावः यदा न जायेत तावत्पर्यन्तम् अस्माभिः कार्यं करणीयं भवेत्। मम भवतः सर्वान् प्रति आग्रहः अस्ति यत् भवन्तः अपि स्वपरिवारेण, मित्रैः, प्रतिवेशिभिश्च उत सहकर्मिभिश्च मिलित्वा स्वच्छताभियाने सहभागिनः अवश्यं भवन्तु। अहं पुनः एकवारं स्वच्छ भारताभियानस्य सफलतायाः कृते भवद्भ्यः सर्वेभ्यः शुभकामनाः प्रयच्छामि। मम प्रियाः देशवासिनः, अस्माकं सर्वेषामपि स्वीये रिक्थविषये गर्वानुभूतिः अस्ति। अहं तु सर्वदा कथयामि, विकासः अपि रिक्थम् अपि। एतदेव कारणम् अस्ति यत् अनतिचिरं कृतायाः संयुक्तराज्य अमेरिका देशस्य यात्रायाः विशेषप्रसङ्गम् आलक्ष्य अहं बहून् सन्देशान् प्राप्नुवन् अस्मि। एकवारं पुनः अस्माकं प्राचीनकलाकृतीनां प्रत्यर्पणविषये अतिमात्रं चर्चा प्रवर्तते। अहम् एतद्विषये भवतां समेषां भावनाः अवगच्छामि। मन की बात कार्यक्रमस्य श्रोतॄन् अपि एतद्विषये विज्ञापयितुमिच्छामि। सखायः संयुक्तराज्य अमेरिका देशस्य मम यात्रावधौ संयुक्तराज्य अमेरिका देशीयेन प्रशासनेन भारताय प्रायः 300 प्राचीनाः कलाकृतयः प्रत्यर्पिताः सन्ति। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः बाइडेन इत्यसौ समभावम्, आत्मभावं च प्रदर्श्य
डेलावेयर इत्यत्र स्वकीये व्यक्तिगतावासे एतासु कतिपयाः कलाकृतीः मां दर्शितवान्। प्रत्यर्पिताः कलाकृतयः टेराकोटा इत्यनेन प्रस्तरेण, गजदन्तेन, काष्ठेन, ताम्रेण, कांस्येन चैतत् प्रभृति धातुभिः निर्मिताः सन्ति। एतासु कलाकृतिषु कतिपयाः तु 4,000 वर्ष पुरातन्याः वर्तन्ते। 4,000 वर्ष पुरातन कलाकृतेः आरभ्य ऊनविंश शताब्दपर्यन्तं निर्मिताः कृतयः संयुक्तराज्य अमेरिका देशेन प्रत्यर्पिताः सन्ति। एतेषु पुष्पाधानिकाः, देवीनां देवानां च टेराकोटा निर्मिताः पट्टिकाः, जैन तीर्थंकराणां प्रतिमाः, भगवतः बुद्धस्य, भगवतः श्रीकृष्णस्य च प्रतिमाः सम्मिलिताः सन्ति। प्रत्यर्पितेषु वस्तुषु पशूनामपि विविधाः आकृतयः वर्तन्ते। पुरुषाणां महिलानां च आकृतियुतानि जम्मू कश्मीरस्य टेराकोटा टाइल्स इत्येतत् तु अत्यन्तं रुचिकराणि सन्ति। कांस्य निर्मिताः भगवतः श्रीगणेशस्य प्रतिमाः अपि वर्तन्ते, याः दक्षिण भारतस्य सन्ति। प्रत्यर्पितेषु वस्तुषु प्रभूतमात्रायां भगवतः विष्णोः चित्राणि अपि सन्ति। एतानि मुख्यरूपेण भारतस्य उत्तर-दक्षिण क्षेत्राभ्यां सम्बद्धानि वर्तन्ते। एताः कलाकृतीः अवलोक्य ज्ञायते यदस्माकं पूर्वजाः सूक्ष्मातिसूक्ष्मतया सर्वत्र अवधानं कुर्वन्ति स्म। कलाविषये तेषां ज्ञानम् उत्कृष्टमासीत्। एतासु बह्वीः कलाकृतीः तस्करणेन अन्यैः अवैधप्रकारैश्च देशात् बहिः नीता आसन्। एषः गभीरः अपराधोऽस्ति। एकदृष्ट्या स्वरिक्थस्य नाशनम् अस्ति एतत्। परं मम प्रसन्नता अस्ति यत् विगते एकस्मिन् दशके एतादृशीनाम् अनेकासां कलाकृतीनाम् अस्माकं विविधानां प्राचीनरिक्थानां च स्वदेशे प्रत्यागमनम् अभवत्। एतस्यां दिशि अधुना भारतम् अनेकैः देशैः सह मिलित्वा कार्यमपि करोति। मम विश्वासोऽस्ति यावत्पर्यन्तं वयं स्वीये रिक्थजाते गर्वम् अनुभवामः तावत् विश्वमपि तस्य सम्माननं करिष्यति। तस्य एव परिणामः एषः अस्ति यदद्यत्वे विश्वस्य अनेके देशाः अस्माकं देशात् नीताः एतादृशीः कलाकृतीः प्रत्यर्पयन्तः सन्ति। मम प्रियाः सखायः, यदि अहं पृच्छेयं कश्चन बालः कया भाषया सर्वथा सरलतया शीघ्रं च शिक्षितः भवति, तर्हि भवताम् उत्तरं भवेत् मातृभाषया। अस्माकं देशे प्रायः 20,000 संख्याकाः भाषाः उपभाषाः च सन्ति। एताः सर्वाः च कस्यचित् मातृभाषा तु सन्त्येव। काश्चन भाषाः तथाभूताः सन्ति यासाम् उपयोगकर्तॄणां संख्या अत्यल्पा वर्तते। परं भवन्तः एतत् ज्ञात्वा प्रसन्नाः भवेयुः यत् तासां भाषाणां संरक्षणाय अद्यत्वे विरलाः प्रयासाः क्रियमाणाः वर्तन्ते। एतादृशी एव एका भाषा अस्ति अस्माकं संथाली भाषा। डिजिटल इनोवेशन इति आंकिक नवाचार माध्यमेन संथाली भाषायै नूतनम् अभिज्ञानपरम् अभियानम् आरब्धमस्ति। अस्माकं देशस्य अनेकेषु राज्येषु निवसन्तः संथाल जनजातीय समुदायस्य जनाः संथाली भाषां वदन्ति। भारतेन सह बांग्लादेशे, नेपालदेशे, भूटानदेशे चापि संथाली भाषकः आदिवासी समुदायः उपस्थितोऽस्ति। संथाली भाषायाः ऑनलाइन इति सद्यस्क माध्यमेन अभिज्ञानार्थम् ओडिसा राज्यस्य मयूरभंज इत्यस्य निवासी श्रीमान् रामजित् टुडु इत्यसौ एकम् अभियानं चालयति। रामजित् महोदयः एतादृशम् एकम् आङ्कीयं पटलं निर्मितवान् यत्र संथाली भाषया सम्बद्धं साहित्यं पठितुं व्यवस्था अस्ति। संथाली भाषा लेखनस्य अपि व्यवस्था वर्तते। वस्तुतः कतिपय वर्षाणां पूर्वं यदा रामजित् वर्यः दूरवाणी प्रयोगम् आरभत तदा तस्य मनसि दुःखमासीत्, यतः असौ स्वमातृभाषायां सन्देशं तत्र द्रष्टुं न शक्नोति स्म। एतदनन्तरं सः संथाली भाषायाः ओल चिकी इत्येतां लिपिं टङ्कयितुम् अवसरान् अन्विष्टवान्। स्वीयैः कतिपय सहयोगिभिः सह असौ ओल चिकी इत्येतां लिपिं टङ्कयितुं प्रविधिं रचितवान्। अधुना च तस्य प्रयासैः संथाली भाषायां लिखिताः लक्षाधिका लेखाः लोकान् यावत् प्राप्नुवन्तः सन्ति। सखायः, यदा अस्माकं दृढसङ्कल्पेन साकं जनसहयोगः अपि युक्तः जायते तदा सम्पूर्ण समाजस्य कृते अद्भुतपरिणामाः अवाप्यन्ते। अस्य अधुनातनम् उदाहरणम् एक पेड़ माँ के नाम इति मातृस्मृतौ वृक्षारोपणस्य अभियानम् अवर्तत।
जनसहयोगस्य एतादृशः दृष्टान्तः वस्तुतः अतीव प्रेरणास्पदः वर्तते। पर्यावरण संरक्षणार्थं समारब्धेऽस्मिन् अभियाने देशस्य प्रत्येकं कोणे जनैः मानकं विरचितम्। उत्तर प्रदेश, गुजरात, मध्य प्रदेश, राजस्थान, तेलंगाना प्रदेशैः लक्षाधिकानां वृक्षाणां रोपणेन नूतनं कीर्तिमानं स्थापितम्। अस्मिन् अभियाने उत्तर प्रदेशे 26 कोटिभ्यः अधिकाः पादपाः रोपिताः। गुजरातवासिनः जनाः 15 कोट्यधिकान् रोपान् रोपितवन्तः। राजस्थाने केवलम् ऑगस्ट मासे एव 6 कोटिभ्यः अधिकाः पादपाः रोपिताः सन्ति। देशस्य सहस्रशः विद्यालयाः अपि अस्मिन् अभियाने सोत्साहं सक्रियं भागं निर्वहन्ति। सखायाः अस्माकं देशे वृक्षारोपणाभियान सम्बद्धाः बहवः दृष्टान्ताः सम्मुखम् आगम्यमानाः वर्तन्ते। एतादृशमेव उदाहरणं तेलंगाना राज्यस्य KN राजशेखरस्य अस्ति। वृक्षारोपणं प्रति अस्य प्रतिबद्धता अस्मान् सर्वान् विस्मितं करोति। असौ प्रायः 4 वर्षपूर्वं वृक्षारोपणाभियानम् आरभत। तेन निर्णीतं यत् प्रतिदिनं वृक्षमेकम् अवश्यं रोपयिष्यामि इति। अनेन दृढव्रतमिव अस्याभियानस्य परिपालनं विहितम्। आसाम्प्रतं तेन 500-1,000 पादपाः रोपिताः वर्तन्ते। महत्वपूर्णमिदं वृत्तमस्ति यदस्मिन् वर्षे दुर्घटना आहतोऽपि असौ स्वीयसङ्कल्पेन विचलितः नैव जातः। अहमेतादृशानां सर्वेषामेव प्रयासानां कृते हृदयेन अभिनन्दनं व्याहरामि। भवतः प्रत्यपि ममाग्रहः अस्ति यन् मातृस्मृतौ वृक्षारोपणस्य अनेन पवित्राभियानेन साकम् अवश्यं सम्मिलिताः भवन्तु इति। मम प्रियाः सखायः, भवद्भिः दृष्टं भवेत् यदस्मान् परितः केचन जनाः सन्ति ये आपत्स्वपि धैर्यं न त्यजन्ति, अपि तु ताभिः किमपि अधिगच्छन्ति। एतादृशी एव एका महिला सुभाश्री अस्ति, यया स्वप्रयासैः दुर्लभानां बहु उपयोगिनीनां औषधीनां अद्भुतम् उद्यानं निर्मितमस्ति। एषा तमिलनाडोः मदुरै वासिनी अस्ति। वृत्त्या शिक्षिका सत्यपि औषधीषु, वनस्पतिषु, औषधीमूलेषु च तस्याः गहनानुरागः वर्तते। तस्यानुरागः 80तमे दशके तदा आरब्धः यदा अस्याः पिता विषसर्पेण दष्टः आसीत्। ततः पारम्परिकौषधीः तस्य पितुः स्वास्थ्यं संरक्षितुं बहु साहाय्यं कृतवती। अस्याः घटनायाः अनन्तरं सा पारम्परिकौषधीनां मूलपादपानां च अन्वेषणम् आरब्धवती। अद्य मदुरै जनपदस्य वेरिचियूर् ग्रामे तस्याः अद्भुतम् औषधोद्यानं वर्तते, यस्मिन् 500 दुर्लभाः औषधपादपाः वर्तन्ते। एतदुद्यानं सज्जीकर्तुं तया बहु परिश्रमः कृतोऽस्ति। एकैकस्य पादपस्य अन्वेषणार्थं तया सुदूरं यावत् यात्राः विहिताः, सूचनाः संगृहीताः, बहुवारं च अन्येषां साहाय्यमपि याचितम्। कोविड काले तया रोगप्रतिरोधिकानाम् औषधीनां जनेभ्यः वितरणमपि विहितम्। अद्य तस्याः औषधि उद्यानं द्रष्टुं सुदूरतः अपि जनाः आयान्ति। एषा सर्वेभ्यः औषधीयपादपानां विषये सूचनाः, तेषाम् उपयोगं च सूचयति। सुभाश्रीः तं परम्परागतम् अस्माकं दायम् अग्रे वहति, या शतशो वर्षेभ्यः अस्माकं संस्कृते अभिन्नांशः वर्तते। तस्य औषधोद्यानम् अस्माकम् अतीतं भविष्येन सह योजयति। तस्याः कृते अस्मत्पक्षतः बह्व्यः शुभकामनाः। सखायः, परिवर्तनशीले अस्मिन् समये वृत्तीनां स्वरूपमपि परिवर्तमानमस्ति। नूतनानां च क्षेत्राणाम् उद्भवः जायते, यथा गेमिंग इत्याभासीया क्रीडा, चित्रचालनं, लघुचलचित्रनिर्माणं, चलचित्रोपकल्पनं, भित्तिपत्ररचनं चेत्यादयः। यदि भवन्तः एतेषु कस्मिन्नपि कौशले दक्षाः सन्ति चेत् तर्हि भवतः प्रतिभा प्रदर्शनार्थं विस्तृतमञ्चः प्राप्तुं शक्यते। यदि भवन्तः केनापि वाद्यसमूहेन सम्बद्धाः सन्ति, सामुदायिकदूरवाण्या वा कृते कार्यं कुर्वन्ति, तदापि भवतां कृते बृहदवसरः उपलब्धः वर्तते। भवतां प्रतिभायाः सृजनकौशलस्य च प्रोत्साहनार्थं भारत सर्वकारस्य सूचना प्रसारण मन्त्रालयेन भारते सृजतु शीर्षकान्तर्गतं 25 उपहूतयः उपस्थापिताः सन्ति। एताः उपहूतयः भवद्भ्यः अवश्यमेव रोचिकाः भविष्यन्ति। कतिपयाः उपहूतयः संगीत, शिक्षा, वञ्चनरोधनादिषु विषयेष्वपि केन्द्रीभूताः सन्ति।
आयोजनेऽस्मिन् नैकाः व्यावसायिकसंस्थाः अपि सम्मिलिताः सन्ति याभिः एताभ्यः उपहूतिभ्यः स्वीय पूर्णसहयोगः उपस्थाप्यते। अभियानेऽस्मिन् सम्मेलितुं भवन्तः wavesindia.org इत्यत्र आत्मानं संयोक्तुं शक्नुवन्ति। अशेष देशस्य सर्वेभ्यः सृजनकर्तृभ्यः ममानुरोधः अस्ति यत् ते अवश्यम् अस्मिन् भागं गृह्णन्तु, आत्मीयं च सृजनकौशलं प्रकाशयन्तु। मम प्रियाः देशवासिनः, मासेऽस्मिन् अन्यस्यापि महत्त्वपूर्णस्य अभियानस्य 10 वर्षाणि पूर्णतां गतानि। अस्याभियानस्य सफलतायां देशस्य बृहदुद्योगेभ्यः लघ्वापणिकानां यावत् सर्वेषामपि योगदानं समाविष्टमस्ति। अहं मेक इन इंडिया इत्यस्य चर्चां करोमि। अद्य अहमेतद् दृष्ट्वा अतीव आनन्दम् अनुभवामि यद् अनेन अभियानेन निर्धनाः, मध्यमवर्गीयाः, सूक्ष्म लघु मध्यमोद्योगाश्च बहु लाभम् अर्जयन्ति। अनेन अभियानेन प्रत्येकं वर्गस्य जनेभ्यः स्वीयां प्रतिभां प्रदर्शयितुम् अवसराः उपस्थापिताः वर्तन्ते। अद्य भारतं विनिर्माणक्षेत्रस्य शक्तिकेन्द्ररूपेण स्थापितमस्ति। देशस्य युवशक्तेः कारणेन समग्रस्य विश्वस्य दृष्टिः अस्मासु केन्द्रिता वर्तते। वाहननिर्माणं स्यात्, वस्त्रोत्पादनं वा, विमानक्षेत्रं भवतु, वैद्युदाण्विकं वा, प्रतिरक्षा वा, प्रत्येकं क्षेत्रे देशस्य निर्यातजातं सततं वर्धमानमस्ति। देशे प्रत्यक्ष विदेशीय निवेशस्य निरन्तरवृद्धिः अपि अस्माकं मेक इन इंडिया अभियानस्य साफल्यगाथां कथयति। वयमधुना मुख्यतया विषयद्वयं प्रति ध्यानं कुर्मः। प्रथमं गुणवत्ता, येन अस्माकं देशे निर्मिताः उत्पादाः विश्वस्तरीयाः भवेयुः। द्वितीयं वोकल फॉर लोकल, येन स्थानीयोत्पादेभ्यः अधिकावधानं सुनिश्चितं स्यादिति। मन की बात माध्यमेन अस्माभिः #myproductmypride इति ममोत्पादः ममाभिमानः विषयेपि चर्चा विहिता अस्ति। स्थानीयोत्पादानां प्रोत्साहनेन देशवासिनः कथं लाभान्विताः भवन्ति इत्येकेन उदाहरणेन अवगन्तुं शक्यते। महाराष्ट्रस्य भण्डारा जनपदे वस्त्राणाम् एका पुरातन परम्परा भण्डारा टसर सिल्क हैंडलूम इत्यस्ति। टसर कौशेयम् आत्मनः संरचना, वर्ण, दृढतानां च कृते प्रसिद्धमस्ति। भण्डारा नगरस्य केषुचित् भागेषु 50 अपि अधिकाः स्वयं सहाय्य समूहाः एतस्य संरक्षणे निरताः वर्तन्ते। एतेषु महिलानां महती सहभागिता वर्तते। इदं कौशेयं सजवं लोकप्रियं जायते, स्थानीयान् च समुदायान् शक्तान् करोति। एषैव हि मेक इन इंडिया इत्यस्य भावना अस्ति। सखायाः उत्सवानां समयेऽस्मिन् भवन्तः पुनरेकदा आत्मानं पुरातनसङ्कल्पेन अवश्यं पुनः संयोजयन्तु। यत्किमपि क्रेष्यन्ति तत् भारतनिर्मितम् एव भवेदिति। यत्किमपि उपहारत्वेन प्रदास्यन्ति तदपि भारतनिर्मितमेव स्यात्। केवलं मृत्तिकादीपानां क्रयः एव वोकल फॉर लोकल नास्ति। भवद्भिः स्वीयक्षेत्रे निर्मितानां स्थानीयोत्पादानां यथासम्भवः प्रचारः करणीयः। एतादृशः यः कश्चन अपि उत्पादः अस्ति यस्योत्पादने भारतस्य कर्मकराणां स्वेदः संयुक्तः अस्ति, यद् भारतस्य भूमौ उत्पादितमस्ति तदस्माकं गौरवमस्ति। अस्यैव गौरवस्य महिममण्डनम् अस्माभिः सर्वथा करणीयमस्ति। सखायाः मन की बात प्रसारणस्य प्रकरणे अस्मिन् आत्मानं भवद्भिः संयोजनेन अतिसुखम् अनुभूतम्। अस्य कार्यक्रमस्य विषये आत्मनः विचारान्, उपक्षेपान् च अस्मान् अवश्यं प्रेषयन्तु। अहं भवतां पत्राणि, सन्देशान् च प्रतीक्षे। कतिपयदिनान्तरे उत्सवकालः आरभते। अस्यारम्भः नवरात्रितः जायते। ततश्च आगामि मासद्वयं यावत् पूजापाठस्य, व्रतोत्सवस्य, आह्लादोत्साहानां चानन्दः परिवेशे व्याप्तः भविष्यति। अहम् आगामिनाम् उत्सवानां कृते भवद्भ्यः सर्वेभ्यः बहुशः अभिनन्दनं व्याहरामि। भवन्तः सर्वे स्वीयपरिवारेण, प्रियजनैश्च साकम् उत्सवानाम् आनन्दम् अनुभवन्तु। अन्यान् च स्वीयानन्दसन्दोहे समाविष्टान् कुर्वन्तु। आगामिनि मासे मन की बात प्रकरणे कतिपयैः अन्यैः नूतनविषयैः सह भवद्भिः सम्मेलिष्यामः। भवद्भ्यः सर्वेभ्यः भूयांशः धन्यवादाः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे।
ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।